श्रीगणेशाय नमः नारद उवाच प्रणम्य देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रणम्य देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्धकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजञ्च धूम्रवर्णं तथाष्टमम् नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशन्तु गजाननं प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च तथाष्टमम् नवमं पालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठे नरः न च विघ्नभायं तस्यासिद्धिकरं प्रभो द्वादशैतानि नामानि त्रिसन्ध्यं यः पठे नरः न च विघ्नभायं तस्यासिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः जपेत् गणपतिस्तो षड्भिर्मासैः फलम् लभे संवत्सरेण सिद्धिञ्च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः பிரதீ நாரத புராண சணேஷஸோ தர்வத்த வீடியோல மர சக்கோத்தும் மழை கலசம்